गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद् भागवते एकादश स्कंधे अथ षड्विंशो अध्यायः। श्री भगवान् उवाच मल्लक्षणमिमं कायं लब्ध्वा मद्धर्म आस्थितः आनन्दं परमात्मानम् आत्मस्थं समुपैति मां गुणमय्या जीवयोन्या विमुक्तो ज्ञाननिष्ठया गुणेषु माया मात्रेषु दृश्यमानेषु वस्तुतः वर्तमानोऽपि न पुमान् युज्यते वस्तुभिर्गुणैः सङ्गं न कुर्याद् शुतां जिष्णोदर्त्रपां क्वचित् तस्यानुगस्तमस्यन्धे पतत्यन्धानुगान्धवत् ऐलः सम्राडिमां गाथाम् अगायत् बृहच्छ्रवाः उर्वशी विरहान्मुह्यन् निर्विण्णः शोकसंयमे त्यक्त्वा आत्मानं व्रजन्तीं तां नग्न उन्मत्तवन्नृपः बिलपन्ननो गाज्जाये घोरे तिष्ठेति विक्लवः बिलपन्नव गाज्जाये घोरे तिष्ठेति विक्लवः कामान् तृप्तोऽनुजुषन् क्षुल्लकान् वर्षयामिनीः न वेदयान्तिर्नायान्तिर्उर्वश्याकृष्टचेतनः। ऐल उवाच अहो मे मोहविस्तारः कामकश्मलचेतसः देव्या गृहीतकण्ठस्य नायुः खण्डा इमे स्मृताः नाहं वेदाभिनिर्मुक्तः सूर्यो वाभ्युदितो मुवा मुषितो वर्षपूगानां वताहानि गतान्युत अहो मे आत्मसम्मोहो येनात्मा योषितां कृतः क्रीडामृगश्चक्रवर्ती नरदेवशिखामणिः सपरिच्छदमात्मानं हित्वा तृणमिवेश्वरं यान्तीं स्त्रियं चान्वगमं नग्न उन्मत्तवद्रुदन् कुतस्तस्यानुभावः स्यात् तेज ईशत्वमेव वा योऽन्वगच्छं स्त्रियं यान्तीं खरवत्पादताडितः किं विद्यया किं तपसा किं त्यागेन श्रुतेन वा किं विवेक्तेन मौनेन स्त्रीभिर्यस्य मनोहृतं स्वार्थस्याकोविदं धिं मां मूर्खं पण्डितमानिनं योऽहमीश्वरतां प्राप्य स्त्रीभिर्गोखरवज्जितः सेवतो वर्षपूगान् मे उर्वश्या अधराशवं न तृप्यत्यात्मभूः कामो बह्निराहुतिभिर्यथा पुंश्चल्यापहृतं चित्तं को न्वन्यो मोचितुं प्रभुः आत्मा रामेश्वरमृते भगवन्तम् अधोक्षरं बोधितस्यापि देव्या मे सूक्तवाक्येन दुर्मतेः मनोगतो महामोहो नापयात्यजितात्मनः किमेतया नोपकृतं रज्ज्वा वा सर्पचेतसः रज्जुस्वरूपा विदुषो योऽहं यद्जितेन्द्रियः क्वायं मलीमसहकायो दौर्गन्ध्याध्यात्मको शुचिः क्व गुणाः सौमनस्याद्या ह्यध्यासो विद्यया कृतः।
पित्रोः किं स्वं नु भार्यायाः स्वामिनोऽग्नेः स्वगृत्रयोः किमात्मनः किं सुहृदामिति यो नावशीयते तस्मिन् कलेवरे मेध्ये तुच्छतिष्ठे विसज्जते अहो सुभद्रं सुनशं सुस्मितं च मुखं स्त्रियः त्वङ्मासरुधिरस्नायुं मेदो मज्जास्ति संहतौ बिन्मूत्रपूये रमतां क्रमीणां कियदन्तरं अथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगान् मनः क्षोभ्यति नान्यथा अदृष्टादश्रुताद्भावान् न भाव उपजायते असंप्रयुञ्जतः प्राणान् साम्यति स्थिमितं मनः तस्मात् संगो न कर्तव्यः स्त्रीषु स्त्रैणेषु चेन्द्रियैः विदुषां चाप्य विश्रब्धः षड्वर्गः किं मादृशां। श्री भगवान उवाच एवं प्रगायन् नृपदेवदेवः स उर्वशी लोकमथो विहाय आत्मानमात्मन्यवगम्य मां वै उपारमज्ञानविधूतमोहः ततो दुःसङ्गमुत्सृज्य सत्सु सज्जेतु बुद्धिमान् सन्त एतस्य छिन्दन्ति मनोव्यासङ्गमुक्तिभिः सन्तोऽनपेक्षामच्चित्ताः प्रशान्ताः समदर्शिनः निर्ममा निरहङ्कारा निर्द्वन्द्वा निष्परिग्रहाः तेषु नित्यं महाभागेषु मत्कथा सम्भवन्ति हितान्नां जुषतां प्रपुनन्त्यघम् ताये शृण्वन्ति गायन्ति ह्यनुमोदन्ति चादृताः मत्पराः श्रद्धानाश्च भक्तिं विन्दन्ति ते मयि भक्तिं लब्धवतः साधोः किमन्यद्वशिष्यते मयि अनन्तगुणे ब्रह्मन् यानन्दानुभवात्मनि यथोपश्रयमाणस्य भगवन्तं विभावशुं शीतं भयोत्तमोप्येति साधून् संसेवतस्तथा निमज्जयोन्मज्जतां घोरे बवाब्दौ परमायणम् सन्तो ब्रह्मविदः शान्ता नौ दृढे वाप्सु मज्जताम् अन्नं हि प्राणिनां प्राण आर्तानां शरणं त्वहं धर्मो वित्तं नृणां प्रेत्य सन्तोर्वाग्बिभ्यतोरणं सन्तो दिशन्ति चक्षुंसि बहिरर्कः समुत्थितः देवता बान्धवाः सन्तः सन्त आत्माहमेव च वैतस्येनस्ततोऽप्येव मुर्वस्यालोकनिःस्पृहः मुक्तसङ्गो महीमेताम् आत्मा रामश्चचारः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे षड्विंशो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ सप्तविंशो अध्यायः। श्री उद्धव उवाच क्रियायोगं समाचक्षो भवदाराधनं प्रभो यस्मात् त्वां ये यथार्चन्ति सात्वताः सात्वतर्षभ एतद्वदन्ति मुनयो मुहुर्निःश्रेयसं नृणां नारदो भगवान् व्यास आचार्योऽङ्गिरसः श्रुतः
निःसृतं ते मुखाम्भोजात् यदाह भगवानुजः पुत्रेभ्यो भृगुमुखेभ्यो देव्यै च भगवान् भवः। एतद् वै सर्ववर्णानाम् आश्रमाणां च सम्मतं श्रेयसामुत्तमं मन्ये स्त्रीशूद्राणां च मानद। एतत् कमलपत्राक्ष कर्मबन्धविमोचनं भक्ताय चानुरक्ताय ब्रूहि विश्वेश्वरेश्वर। श्री भगवान् उवाच नह्यन्तोऽनन्तपारस्य कर्मकाण्डस्य चोद्धव संक्षिप्तं वर्णयिष्यामि यथा वदनुपूर्वशः। वैदिकस्तान्त्रिको मिश्र इति मे त्रिविधो मखः त्रयाणामीप्सितेनैव विधिना मां समर्चयेत्। यदा स्वनिगमेनोक्तं द्विजत्वं प्राप्य पुरुषः यथा यजेत मां भक्त्या श्रद्धया तन्निबोध मे। अर्चायां स्थण्डिलेऽग्नौ वा सूर्ये वा सुहृदि द्विजे द्रव्येण भक्तियुक्तोर्चेत् स्वगुरुं मां मायया। पूर्वं स्नानं प्रकुर्वीत द्योतदन्तोऽङ्गशुद्धये उभयैरपि च स्नानं मन्त्रैर्मृद्ग्रहणादिना। सन्ध्योपास्त्यादिकर्माणि वेदेनाचोदितानि मे। पूजां तैः कल्पयेत् सम्यक् सङ्कल्पः कर्म पावनीं। शैली दारुमयी लौही लेप्यालेख्या च सैकती मनोमयी मणिमयी प्रतिमाष्टविधा स्मृता। चलाचलेति द्विविधा प्रतिष्ठा जीवमन्दिरम् उद्वासावाहनेन स्तः स्थिरायामुद्धवार्चने। अस्थिरायां विकल्पः स्यात् स्थण्डिले तु भवेद्वयं स्नपनं त्वविलेप्यायाम् अन्यत्र परिमार्जनम्। द्रव्यैः प्रसिद्धैर्मद्यागः प्रतिमादिष्वमायिनः भक्तस्य च यथा लब्धैर्हृदि भावेन चैव हि। स्नानालङ्करणं प्रेष्ठम् अर्चायामेव तूर्धव स्थण्डिले तत्त्वविन्यासो बहनावाज्य अप्लुतं हविः। सूर्ये चाभ्यर्हणं प्रेष्ठं सलिले सलिलादिभिः श्रद्धयोपाहृतं प्रेष्ठं भक्तेन मम वार्यपि। भूर्यप्यभक्तोपहृतं न मे तोषाय कल्पते गन्धो धूपः सुमनसो दीपोन्नाद्यं च किं पुनः। शुचिसंभृतसंभारः प्राग्दर्भैः कल्पितासनः आसीनः प्रागुदग्वार्चे अर्चायामथ सम्मुखः। कृतन्यासः मदर्चां पाणिनां व्रजेत्। कलशं प्रोक्षणीयं च यथावदुपसाधयेत्। तद्भिर्देवयजनं द्रव्यान् यात्मानमेव च प्रोक्ष्य पात्राणि त्रीण्यद्भिस्तैस्तैर्द्रव्यैश्च साधयेत्। पाद्यार्घ्याचमनीयार्थं त्रीणि पात्राणि दैशिकः हृदा श्रीष्णार्थशिखया गायत्र्या चाभिमन्त्रयेत्।
पिण्डे वायव्यग्निसंशुद्धे हृत्पद्मस्थां परां मम अन्वीं जीवकलां ध्यायेन् नादान्ते सिद्धभावितां तयात्मभूतया पिण्डे व्याप्ते सम्पूज्य तन्मया आवाह्यार्चादिषु स्थाप्य न्यस्ताङ्गं मां प्रपूजयेत् पाद्योपस्पर्शाहणान् दीनुपचारान् प्रकल्पयेत् धर्मादिभिश्च नवभिः कल्पयित्वाशनं मम पद्मष्टदलं तत्र कर्णिकाकेशरोज्ज्वलम् उभाभ्यां वेदतन्त्राभ्यां मह्यं तु भयसिद्धये सुदर्शनं पाञ्चजन्यं गदासीषु धनुर्हलान् मुसलं कौस्तुभं मालां श्रीवत्सं चानुपूजयेत् नन्दं सुनन्दं गरुडं प्रचण्डं चण्डमेव च महाबलं बलं चैव कुमुदेक्षणं दुर्गां विनायकं व्यासं विश्वक्सेनं गुरून् सुरान् स्वे स्वे स्थाने त्वभिमुखान् पूजयेत् प्रोक्षणादिभिः चन्दनोसीरकर्पूर कुङ्कुमा गुरुवासितैः सलिलैः स्नापयन्मन्त्रैर्नित्यदा विभवेशति स्वर्णघर्मानुवाकेन महापुरुषविद्यया पौरुषेणापि सूक्तेन सामभिराजनादिभिः वस्त्रोपवीताभरणपत्र षड्गन्धलेपनैः अलङ्कुर्वीत सप्रेम मद्भक्तो मां यथोचितं पाद्यमाचमनीयं च गन्धं सुमनसोक्षुतान् धूपदीपोपहार्याणि दद्यान्मे श्रद्धयार्चकः गुणपायस सर्पींषि शुष्कुल्यापूपमोदकान् संयावदधिषूपांश्च नैवेद्यं प्रतिकल्पयेत् अव्यङ्गोन्मर्दनादर्शद दन्तधावाभिषेचनम् अन्नाद्यगीतनृत्यादि पर्वणि श्रुतान्वहं विधिना विहिते कुण्डे मेखलागतवेदिभिः अग्निमाधाय परितः समूहेत पाणिनोदितम् परिस्तीर्याथ परयुक्षेद अन्वाधाय यथाविधि प्रोक्षण्यासाद्य द्रव्याणि प्रोक्ष्याग्नौ भावयेतु मां तप्तजाम्बूनदप्रख्यं शङ्खचक्रगदाम्बुजैः लसच्चतुर्भुजं शान्तं पद्मकिञ्जल्कवाससं स्फुरत्किरीटकटककटिसूत्रवरङ्गदं श्रीवत्सवक्षसम्भ्राजत् कौस्तुभं वनमालिनं ध्यायन्नभ्यर्च्य दारूणि हविषा विघृतानि च प्रास्याज्यभागावाघारौ दत्त्वा चाज्यप्लुतं हविः जुहुयान्मूलमन्त्रेण षोडशसावधानतः धर्मादिभ्यो यथा न्यायं मन्त्रैः स्वेष्टीकृतं बुधः अभ्यर्च्यार्थ नमस्कृत्य पार्षदेभ्यो बलिं हरेत् मूलमन्त्रं जपेत् ब्रह्म स्मरन्नारायणात्मकं दत्त्वा च मन्मुच्छेषं विश्वक्सेनाय कल्पयेत् मुखवासं सुरभिमत ताम्बूलाद्यमर्थाह्ययेत् उपगायन् गृह्णन् नृत्यन्
कर्माण्यभिनयन् मम मत्कथाः श्रावयन् शृण्वन् मुहूर्तं क्षणिको भवेत्। स्तवैरुच्चावचैः स्तोत्रैः पौराणैः प्राकृतैरपि स्तुत्वा प्रसीद भगवन्निति वन्देत दण्डवत्। शिरो मत्पादयोः कृत्वा बाहुव्यां च परस्परं प्रपन्नं पाहि मामीश भीतं मृत्युग्रहणवत् इति शेषां मया दत्तां शिरस्याधाय सादरम् उद्वासे चेद् उद्वास्यं ज्योतिर्ज्योतिषि तत्पुनः अर्चादिषु यदा यत्र श्रद्धा मां तत्र चार्चयेत्। सर्वभूतेष्वात्मनि च सर्वात्माहं वस्थितः। एवं क्रियायोगपथैः पुमान् वैदिकतान्त्रिकैः अर्चन्नुभयतः सिद्धिं मत्तो विन्दत्यभीप्सितां। मदर्चां सम्प्रतिष्ठाप्य मन्दिरं कारयेत् दृढं। पुष्पोद्यानानि रम्याणि पूजायात्रोत्सवाश्रितान्। पूजादीनां प्रवाहार्थं महापर्वश्वथान्वहं। क्षेत्रापणपुरग्रामान् तत्त्वा मत्साष्टितामियात्। प्रतिष्ठया सार्वभौमं सद्मना भुवनत्रयं। पूजादिना ब्रह्मलोकं त्रिभिर्मत्साम्यतामियात्। मामेव नैरपेक्षेण भक्तियोगेन विन्दति भक्तियोगं सलभते। एवं यः पूजयेत् मां यः स्वदत्तां परैर्दत्तां हरेत् शूरविप्रयोः। वृत्तिं स जायते विद्भुग् वर्षाणां युतायुतं। कर्तुश्च सारथेर्हेतुरनुमोदितुरेव च। कर्मणां भागिनः प्रेत्ये भूयो भूयसि तत्फलम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे 27 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयमस्तु गोविन्दं तुभ्यमेव समर्पयेत्।